నామాష్టకం పఠిస్తున్నవారు బాలసుబ్రమణ్యం కలవలపల్లి శ్రీ విష్ణురువాచ గణేషం ఏకదంతంచేరంబం విఘ్ననాయకం లంబోదరం సూర్పకర్ణం గజవక్ం గుగ్రజం नामाष्टार्धं च पुत्रस्य शृणुमातः हरप्रिये स्तोत्राणां सारभूतं च सर्वविघ्नहरं परं ज्ञानवाचको गश्च णश्च निर्वाणवाचकः तयोरीशं परं ब्रह्म गणेशं प्रणमाम्यहम् एकशब्दः प्रधानार्थो दन्तस्य बलवाचकः बलं प्रधानं सर्वस्मात् एकदन्तं नमाम्यहम् दीनार्थवाचको हेश्च रम्भः पालकवाचकः दीनानां परिपालकं हे रम्भं नमाम्यहम् विपत्तिवाचको विघ्नो नायकः खण्डनार्थकः विपत्खण्डनकारकं नमामि विघ्ननायकम् विष्णुदत्तैश्च नैवेद्यैः यस्य लम्बोदरं पुरा पित्रा दत्तैश्च विविधैर्वन्दे लम्बोदरं च सूर्पाकारौ च यत्कर्णौ विघ्नवारणकारणौ सम्पदौ ज्ञानरूपौ च शूर्पकर्णं नमाम्यहम् विष्णुप्रसादपुष्पं च मुनिदत्तकम् तं गजेन्द्रवक्त्रयुक्तं गजवक्त्रं नमाम्यहम् गुहस्याग्रे च जातोऽयम् आविर्भूतो हरालये वन्दे गुहाग्रजं देवं सर्वदेवाग्रपूजितम् एतन्नामाष्टकं स्तोत्रं नानार्थसंयुतं सुभं त्रिसन्ध्यं यः पठे नित्यं स सुखी सर्वतो जयी ततो विघ्नाः पलायन्ते वैनतेयाद्यधोरगाः गणेश्वरप्रसादेन महाज्ञानी भवेद्ध्रुवम् पुत्रार्थी लभते पुत्रं भार्यार्थी विपुलां श्रियं महाजडः कपीन्द्रस्य महाजडः कवीन्द्रस्य विद्यावां च भवेद्ध्रुवम् इति श्रीब्रह्मवैवर्ते गणपतिखण्डे विष्णोपदिष्टं श्रीगणेशनामा